अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम्। एतस्मिन् DD न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य आभासीयमाध्यमेन वृत्यवसर प्रख्यापके मेलके 51,000-अधिकेभ्यः नवनियुक्तेभ्यः युवभ्यः नियुक्तिपत्राणि वितरेत्। अशेषे हि देशे 47 स्थानेषु भवेत् एतद् आयोजनम्। संयुक्तराज्यामेरिकादेशस्य विदेशमन्त्री मार्को रूबियो इत्यसौ अद्य प्रभृति भारतस्य 4-दिवसीययात्रायां प्रधानमन्त्रिणं नरेन्द्रमोदिनं सम्मिलेदसौ। मे मासस्य 26 दिनाङ्के समायोक्ष्यमाणे क्वाड समूहस्य उपवेशने अपि भवेत् सम्मिलितः असौ। भीषणातपेन सामान्यं जनजीवनम् अत्यन्तं दुष्प्रभावितं तावत् ऋतुविज्ञान विभागेन उत्तरप्रदेश, मध्यप्रदेश, महाराष्ट्र राज्येषु अद्य प्रकाशिता निदाघलहर्याः संकटपरा रक्तवर्णमयी संचेतना। अपरत्र दिल्ली, हरियाणा, चंडीगढ़ इत्येतेषु प्रदेशेषु ग्रीष्मर्तोः नारंगवर्णमयी जनसंचेतना ख्यापिता। CBSE इत्येतेन शिक्षामण्डलेन 12 कक्षायाः परीक्षायाः उत्तरपुस्तिकायाः स्कैन कॉपी इत्येतां प्रतिं प्राप्तुम् अन्तिमतिथिः श्वः यावत् संवर्धिता। पुनर्मूल्यांकनस्य आवेदनार्थं मिलेत् इतोपि साम्प्रतं दिनद्वयस्य समयः। अथ भारतीय टेनिस क्रीडकः यूकी भाम्बरी इत्यसौ एतस्मिन् सत्रे प्रथमवारं ATP इत्येतस्य अन्तिमचक्रे स्थानं प्राप्तवान्। न्यूजीलैंड देशस्य माइकल विनस इत्येतेन सह जेनेवा ओपन इत्येतस्य युगलस्य अन्त्यचक्रे स्थानम् अधिगतवान् असौ। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेन्द्र मोदी अद्य प्रातः 11 वादने आभासीयमाध्यमेन वृत्यवसर प्रख्यापके मेलके 51,000-अधिकेभ्यः नवनियुक्तेभ्यः युवभ्यः नियुक्तिपत्राणि वितरेत्। अशेषे हि देशे 47 स्थानेषु एतद् आयोजनं भवेत्। तावत् अत्र प्रधानमन्त्रिणः सम्बोधनमपि भवेत् इति विशेषतः अवधातव्यम्। क्वाड इत्येतस्य विशेषसमूहस्य विदेशमन्त्रिणाम् उपवेशनं मे मासस्य 26 दिनाङ्के नवदिल्ल्याम् अनुष्ठितं भवेत्। ऑस्ट्रेलिया, जापान, संयुक्तराज्यामेरिका देशानां विदेशमन्त्रिणः एतस्मिन् उपवेशने भारतीयविदेशमन्त्रिणः डॉ. एस जयशंकर इत्येतस्य उपस्थित्यां तावत् भवेत्। साइप्रस देशस्य राष्ट्रपतिः निकोस क्रिस्टोडोलाइड्स इत्यसौ प्रधानमन्त्रिणं नरेन्द्र मोदिनं नवदिल्ल्यां हैदराबाद हाउस इत्यत्र सम्मिल्य द्विपक्षस्तरीयं संवादं विहितवान्। एतदवसरे नेतृद्वयेन पारस्परिकहितसन्धारकेषु विभिन्नप्रकरणेषु विशिष्य विमर्शः अपि विहितः। पश्चिमबंगालराज्ये विधिव्यवस्थां स्थापयितुम् अथ निर्वाचनात् पश्चात् हिंसायां नियन्त्रणम् आधृत्य केन्द्रप्रशासनं महनीयं निर्णयं गृहीतवत्। राज्यप्रशासनस्य अनुरोधं स्वीकृत्य गृहमन्त्रालयेन राज्ये केन्द्रीयसुरक्षाबलानां 500 समवायानां नियुक्तिः अक्टोबर मासं यावत् भवेत् इति निर्धारितं विहितमस्ति। निर्वाचनात् परं समागतानां हिंस्रघटनानाम् अनन्तरं केन्द्रीयबलानि अथ राज्यारक्षिबलानि संयुक्तरूपेण सम्बद्धम् अभियानं प्रचालयन्ति। मध्यप्रदेशोच्चन्यायालयस्य आदेशात् पश्चात् धारस्थले दिव्यै सरस्वत्यै समर्पिते भोजशाला मन्दिरे प्रातःकालिकं पूजनाद्यनुष्ठानं समारब्धम्। न्यायालयस्य आदेशात् परं भोजशाला परिसरे शुक्रवासरे नमाज इत्येतदर्थम् अनुमतिः न प्रदत्तं गता। आरक्षिबलेन स्पष्टीकृतं यत् उच्चन्यायालयीयनिर्णयस्य पालनं भवेत्, परं कलहकारिणी परिस्थितिः न कथमपि सोढा स्यात् इति। एतत् प्रकरणं समाश्रित्य क्षेत्रे तस्मिन् सुरक्षा संवर्धिता अस्ति। अपरत्र ड्रोन इत्येतेन यन्त्रेण अपि निरीक्षणकार्यं तत्र सततं दृष्टिं गतम्। जिले में और नगर में शांति व्यवस्था बनाए रखने के लिए हमने विभिन्न माध्यमों से अपील की है
और उसी के तारतम्य में जो हमारी इस विषय पर जो प्रतिबद्धता है उसके लिए हम पुनः पैदल फ्लैग मार्च निकाल के सभी जो समुदायों से अपील कर रहे हैं, जिससे कि जो है इसमें मैसेज लाउड एंड क्लियर हो। इसके अलावा जो सोशल मीडिया के जितने प्लेटफॉर्म्स हैं उन पे भी हम कड़ी नजर रख रहे हैं, जिससे कोई भी ऐसी भ्रामक जानकारी, संदेश या अफवाह प्रसारित ना हो जो कि शांति व्यवस्था को खराब करे। सोशल मीडिया या मीडिया के माध्यम से माननीय उच्च न्यायालय के निर्णय का गलत अनुवाद कर रहे हैं, गलत इंटरप्रिटेशन कर रहे हैं। मैं उनको आखिरी बार समझाइश देने आया हूं। अब तक का समय उनका था, अब तक मतलब गुरुवार की शाम का जो ये समय है वो उन तक का था। अब जो है वो कानून का पालन होगा, विधि का शासन होगा। जिसकी हिम्मत है, जिसको लगता है वो ऐसा कर सकता है, हम उसके लिए पूरी तरीके से तैयार हैं। बकरीद पर्वणः सन्दर्भे दिल्ली प्रशासनस्य विकासमन्त्री कपिलमिश्रः पशुकल्याणसम्बद्धानां नियमानां कठोरतया पालनाय निर्देशान् प्राख्यापयत्। असौ अवदत् यत् बकरीद पर्वणः अवसरे दिल्ल्यां गोवंशस्य नाम साक्षात् गवां न अथ तद्वत्सानाम् उष्ट्राणाम् अन्येषां च निषिद्धानां प्राणिनां बलिदानं सर्वथा अवैधानिकमस्ति इति। अथ तेन साक्षादुक्तं यत् एवं कर्तुं प्रयतमानानां विरुद्धम् अपराधप्रकरणानुगुणं निश्चयेन आचरिष्यते इति। बकरीद के त्योहार के अवसर पर दिल्ली में गौवंश, गाय, बछड़ा तथा ऊंट व अन्य प्रतिबंधित जानवरों की कुर्बानी पूरी तरह से गैर कानूनी है और ऐसा करने पर या ऐसा करने की कोशिश करने पर आपराधिक मामला दर्ज किया जाएगा, कानूनी कार्रवाई की जाएगी। इसी के साथ साथ सार्वजनिक स्थानों पर, सड़कों में, गलियों में, सार्वजनिक स्थलों पर कुर्बानी भी पूरी तरह से प्रतिबंधित है, इसकी अनुमति नहीं है और ऐसा करने वालों पर भी कानूनी कार्रवाई की जाएगी। इसी के साथ साथ मार्केट में जानवरों की अवैध रूप से खरीद फरोख्त करना, सड़कों में, गलियों में मार्केट लगा के पशुओं को बेचना, खरीदना, ये भी पूरी तरह से गैर कानूनी है, इसकी अनुमति नहीं है। दिल्ली प्रशासनेन राष्ट्रीय राजधान्यां जलसंरक्षणस्थितेः सुदृढीकरणार्थं विशिष्टः पदक्षेपः विहितः अस्ति। एतस्य पदक्षेपस्य अन्तर्गतं प्रावृशः पूर्वं 75 संख्याकेषु प्रशासकीयविद्यालयेषु वर्षाजलसञ्चयनस्य प्रणालयः पुनर्जीविताः अथ कार्यान्विताः भवेयुः। दिल्ल्याः मुख्यमन्त्रिपदासीन रेखा गुप्ता इत्यसौ अवदत् यत् एतेन पदक्षेपेण भूयोऽपि 50 कोटि लीटर् परिमितवर्षाजलसञ्चयनस्य वार्षिकक्षमतायाः आशा अस्ति। एतस्य पदक्षेपस्य उद्देश्यं भूजलस्य पुनर्भरणपरिष्करणं, सततजलोपयोगस्य संवर्धनं च अस्ति। तया एतदपि उक्तं यत् प्रशासनेन परिष्कारात्मककार्ययोजना निर्मिता अस्ति, यस्याः अन्तर्गतं जलसंशोधनार्थं विभिन्नानि कार्याणि सम्मिलितानि सन्ति। रेखा गुप्ता इत्यसौ अग्रे अवदत् यत् प्रशासनं दिल्ली जलमण्डलेन अनुमोदितम् एहसास इत्याख्यं प्रारूपम् अङ्गीकरिष्यति, यद्धि अल्पमूल्यव्ययार्थं सुप्रसिद्धमस्ति इति। भीषणतपेन सामान्यं जनजीवनम् अत्यन्तं दुष्प्रभावितम् आलक्ष्यमाणमस्ति। ऋतुविज्ञानविभागेन तावत् उत्तरप्रदेश, मध्यप्रदेश, महाराष्ट्र राज्येषु अद्य निदाघलहर्याः सङ्कटपरा रक्तवर्णमयी सञ्चेतना विशेषतः प्रकाशिता अस्ति। अपरत्र दिल्ली, हरियाणा, चण्डीगढ़ इत्येतेषु प्रदेशेषु अपि ग्रीष्मर्तोः नारङ्गवर्णमयी जनसञ्चेतना ऋतुविज्ञानविभागेन प्रकाशिता अस्ति। तावत् संवर्धमानं निदाघलहर्याः प्रकोपं समीक्ष्य दिल्ली प्रशासनेन राजधान्याः विविधभागेषु विशिष्टानि शीतयुतानि केन्द्राणि प्रतिष्ठापितानि सन्ति, येन ग्रीष्मर्तुगतातपाधिक्येन क्लान्ताः जनाः सौख्यं प्राप्स्यन्ति। तावदेतेषु सुविधाकेन्द्रेषु आसनव्यवस्था, व्यजनसौविध्यम् अथ पेयजलस्य व्यवस्था अपि विहिता अस्ति। राजधान्यां नवदिल्ल्याम् आगम्यमानेभ्यः यात्रिकेभ्यः विहितः एषः पदक्षेपः नूनं स्वागतयोग्यः अस्ति। CBSE इत्येतेन शिक्षामण्डलेन 12 कक्षायाः परीक्षायाः उत्तरपुस्तिकायाः स्कैन् कॉपी इत्येतां प्रतिं प्राप्तुम् अन्तिमः दिनाङ्कः श्वः यावत् संवर्धितः अस्ति। ध्यातव्यमस्ति यत् पुनर्मूल्याङ्कनस्य आवेदनार्थं साम्प्रतं दिनद्वयस्य अधिकः समयः सम्प्राप्तः स्यात् इति।
अमेरिकन इंस्टीट्यूट ऑफ एरोनॉटिक्स एंड एस्ट्रोनॉटिक्स नाम AIAA इत्यतया संयुक्तराज्यामेरिकीय संस्थया भारतस्य तृतीयं चन्द्रयानं नाम चन्द्रं प्रति प्रेषितं सफलम् अभियानं गोडार्ड एस्ट्रोनॉटिक्स अवार्ड इत्येतेन सम्मानेन अलङ्कृतं जातम्। संयुक्तराज्यामेरिकादेशे भारतस्य राजदूतः विनय क्वात्रा इत्यसौ विशिष्टे कार्यक्रमे भारतीयान्तरिक्षानुसन्धानसङ्घटनपक्षतः सम्माननम् एतत् स्वीकृतवान्। गतेषु दिवसेषु आरब्धः दावाग्निः संयुक्तराज्यामेरिकादेशस्य कैलिफोर्निया क्षेत्रे तीव्रवायुकारणात् सततं क्षतिकारकः एव अनुभूयमानः अस्ति। कैलिफोर्निया इत्यत्र तीव्रतररीत्या 80+100 अधिकपरिमितक्षेत्रं यावत् दावाग्निः एषः प्रसृतः एव इति संसूच्यमानम्। अवधेयास्पदमस्ति यत् दावाग्निमेतं नियन्तुं 200 अग्निशमनकर्मिणः उदग्रयानादीनि च सततं तत्र कार्यमाचरन्ति। तावत् तत्रत्यं प्रशासनम् अधिकं जागरूकं सत् सबलम् आदेशं प्रख्याप्य अनेकमार्गाणां तत्तत् क्षेत्रसम्बद्धानां पिधानमपि विहितवदस्ति। युगाण्डादेशे एबोला संक्रमणस्य संवर्धमानं संकटम् अभिलक्ष्य काङ्गोदेशेन सह प्रवर्तमानाः सार्वजनिकपरिवहनसेवाः अस्थायीरूपेण निलम्बिताः विहिताः। तत्रत्यस्य स्वास्थ्यमन्त्रालयस्य अनुसारेण प्रतिबन्धः एषः 4 सप्ताहावध्यर्थं कार्यान्वितः भवेत्, यस्य अन्तर्गतं देशद्वयमध्यवर्तिनी परिवहनसेवा पिहिता भवेत्, परं वस्तुवाहकपरिवहनव्यवस्था यथावदेव सञ्चालिता स्यात्। राजधान्यां नाम कम्पालानगर्यां किबुली मुस्लिम् इत्येतस्मिन् चिकित्सालये चिकित्सावधौ इबोला संक्रमणेन रोगिणः मृत्युः अभवत्। तदनु संक्रमणं रोद्धुं निरीक्षणकार्याणि अथ नियन्त्रणोपायाः तीव्रतररीत्या तत्र प्रवर्तन्ते। अवधातव्यमस्ति यत् विश्वस्वास्थ्यसङ्घटनेन प्रकोपः एषः वैश्विकस्वास्थ्यापत्स्थितित्वेन घोषितः अस्ति इति। भारतीय टेनिस् क्रीडकः यूकी भाम्बरी इत्यसौ एतस्मिन् सत्रे प्रथमवारम् ATP इत्येतस्य अन्तिमचक्रे स्थानं प्राप्तवान्। न्यूजीलैण्ड् देशस्य माइकल विनस् इत्येतेन सह जेनेवा ओपन् इत्येतस्य युगलस्य अन्त्यचक्रे असौ स्थानम् अधिगतवान् इति अवधातव्य तथ्यम्। प्रियाः वार्तावली वीक्षकाः, संस्कृतजगता सम्बद्धः वार्तावली इत्याख्यः कार्यक्रमः अद्य सायं 7:30 DD न्यूज़ वाहिन्याम् अर्थात् अत्रैव प्रसारितः स्यात्। एतस्य कार्यक्रमस्य पुनः प्रसारणं जानन्तीव भवन्तः यत् श्वः अर्थात् रविवासरे प्रातः 7 भवेत् इति। पश्यन्तु तावत् साम्प्रतं कार्यक्रमेण सम्बद्धम् एतत् प्रचारचलचित्रम्। शक्त्या विना शिव यत्र कुत्रापि संस्कृति सभ्यता विषय चिन्तनम् अस्ति तत्र सर्वत्र सोमनाथ विषये जनाः विशिष्टम् आयोजनं कुर्वन्ति। शिवाय नमो नमः सुन्दरताण्डवाय। एतेन सहैव वार्ता संस्करणम् एतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।